या वेदादिषु गायत्री। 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 सर्वव्यापी महेश्वरी। सर्वव्यापी महेश्वरी। सर्वव्यापी महेश्वरी। सर्वव्यापी महेश्वरी। सर्वव्यापी महेश्वरी। सर्वव्यापी महेश्वरी। या वेदादिषु गायत्री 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 सर्वव्यापी महेश्वरी। ऋग्यजुस्सामाथर्वैश्च। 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 तन्मे मनः शिवसङ्कल्पमस्तु। तन्मे मनः शिवसङ्कल्पमस्तु। ऋग्यजुस्सामाथर्वैश्च। ऋग्यजुस्सामाथर्वैश्च। तन्मे मनः शिवसङ्कल्पमस्तु। तन्मे मनः शिवसङ्कल्पमस्तु। ऋग्यजुस्सामाथर्वैश्च। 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 तन्मे मनः शिवसङ्कल्पमस्तु। यः सर्वे सर्ववेदैश्च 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 तन्मे मनः शिवसङ्कल्पमस्तु। यो वै देवं महादेवं प्रयतः प्रणतः शुचिः। यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु। यो वै देवं महादेवं प्रयतः प्रणवः शुचिः। यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु। यो वै देवं महादेवं प्रयतः प्रणतः शुचिः। यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु। प्रयतः प्रणवोङ्कारम्। प्रयतः प्रणवोङ्कारम्। प्रयतः प्रणवोङ्कारम्। प्रयतः प्रणवोङ्कारम्। प्रयतः प्रणवोङ्कारम्। प्रयतः प्रणवोङ्कारम्। प्रणवं पुरुषोत्तमम्। प्रणवं पुरुषोत्तमम्। प्रणवं पुरुषोत्तमम्। प्रणवं पुरुषोत्तमम्। प्रणवं पुरुषोत्तमम्। प्रणवं पुरुषोत्तमम्। प्रयतः प्रणवोङ्कारम्। प्रयतः प्रणवोङ्कारम्। प्रणवं पुरुषोत्तमम्। प्रणवं पुरुषोत्तमम्। प्रयतः प्रणवोङ्कारं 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 प्रणवं पुरुषोत्तमम्। ओङ्कारं प्रणवात्मानन्। ओङ्कारं प्रणवात्मानन्। ओङ्कारं प्रणवात्मानन्। ओङ्कारं प्रणवात्मानन्। ओङ्कारं प्रणवात्मानन्। ओङ्कारं प्रणवात्मानन्। तन्मे मनः शिवसङ्कल्पमस्तु। तन्मे मनः शिवसङ्कल्पमस्तु। ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु। ओङ्कारं प्रणवात्मानं। प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु। ओंकारं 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 प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु। प्रयतः प्रणवोंकारं प्रणवं पुरुषोत्तमम्। ओंकारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु। प्रयतः प्रणवोंकारं प्रणवं पुरुषोत्तमम्। ओंकारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु। प्रयतः प्रणवोंकारं प्रणवं पुरुषोत्तमम्। ओंकारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु। या वेदादिषु गायत्री सर्वव्यापी महेश्वरी। ऋग्यजुस्सामाथर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु। यो वै देवं महादेवं प्रयतः प्रणतः शुचिः। यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु। प्रयतः प्रणवोंकारं प्रणवं पुरुषोत्तमम्। ओंकारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु। या वेदादिषु गायत्री सर्वव्यापी महेश्वरी। ऋग्यजुस्सामाथर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु। यो वै देवं महादेवं प्रयतः प्रणवः शुचिः। यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु। प्रयतः प्रणवोंकारं प्रणवं पुरुषोत्तमम्। ओंकारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु। या वेदादिषु गायत्री सर्वव्यापी महेश्वरी। ऋग्यजुस्सामाथर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु। यो वै देवं महादेवं प्रयतः प्रणवः शुचिः। यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु। प्रयतः प्रणवोंकारं प्रणवं पुरुषोत्तमम्। ओंकारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम्। येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। येन कल्पानि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति। यत्सम्मितं मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्म अन्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथे सुधीराः। यदपूर्वं यक्षमन्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। सुषारविरष्टानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। प्रविष्टै यदचरैयविष्टं तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचस्तामयजोगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। यदत्र षष्टं दृशतगुं सुवीर्यै यज्ञस्य गुह्यन्नवनावमायम्। दश पञ्च त्रिगुंशते यत्परं तन्मे मनः शिवसङ्कल्पमस्तु। यज्जाग्रतो दूरमुदैतु सर्वं तत्सुप्तश्च तथैवेति। दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येनेनो विश्वं जगतो बभूव येनेवापि महतो जातवेदाः। तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु। ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च। येनेदं जगद्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। ये मनोहृदयं ये च देवा ये दिव्या आपो ये सूर्यरश्मिः। ये श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु। अचिन्त्यं च प्रमेयं च व्यक्तपरं च यत्। सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु। एका च दश च शतं च सहस्रं चायुतं च। नियुतं च प्रयुतं चार्बुदं च नैर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु। ये पञ्च पञ्चादश शतगुं सहस्रमयुतं निर्बुदं च। ते अग्निचित्तेष्टकास्तागुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु। वेदाहमेदं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात्। यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु। यस्येदं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुत इन्दुम्। स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु। परात् परतरं ब्रह्म तत्परात् परतो हरिः। यत्परात् परतो धीशं तन्मे मनः शिवसङ्कल्पमस्तु। परात् परतरं चैव तत्पराच्चैव यत्परम्। यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु। या वेदादिषु गायत्री सर्वव्यापी महेश्वरी। ऋग्यजुस्सामाथर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु। यो वै देवं महादेवं प्रयतः प्रणतः शुचिः। यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु। प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम्। ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम्। येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति। यत्संमितं मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विततेषु धीराः। यदपूर्वं यक्षमन्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। तुषारतिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। हृत्प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजुगुंषि यस्मिन् प्रतिष्ठा रशनाभाविभारा। यस्मिग्गश्चित्तकं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यदत्र षष्ठं त्रिशतगुं सुवीर्यै यज्ञस्य गुह्यन्नवनावमाय्यम्। 10 5 30 यत्परं तन्मे मनः शिवसङ्कल्पमस्तु। यज्जाग्रतो दूरमुदैतु सर्वं तत्सुप्तस्य तथैवेति। दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येनेदौ विश्वं जगतो बभूव ये देवापि महतो जातवेदाः। तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमा तन्मे मनः शिवसङ्कल्पमस्तु। ये नद्यो पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च। येनेदं जगत्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः। ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु। अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत्। सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु। 1 च 10 च 100 च 1000 चायुतं च। नियुतं च प्रयुतं चार्बुदं च न्यर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु। ये 5 15 शतगुं सहस्रमयुतं निर्बुदं च। ते अग्निचित्तेष्टकास्तागुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु। वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात्। यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु। यस्येदं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुत इन्दुम्। स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु। परात् परतरं ब्रह्म तत्परात् परतो हरिः। यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु। परात् परतरं चैव तत्परा चैव यत्परम्। यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु। या वेदादिषु गायत्री सर्वव्यापी महेश्वरी। ऋग्यजुस्सामाथर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु। यो वै देवं महादेवं प्रयतः प्रणवः शुचिः। यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु। प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम्। ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम्। येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति। यत्सम्मितं मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदतेषु धीराः। यदपूर्वै यक्षमन्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। सुषारधिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। प्रविष्टै यदचरय्यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचस्सामयजुगुंसि यस्मिन् प्रतिष्ठा रशना भाविभाराः। यस्मिन् सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यदत्र षष्ठं त्रिशतकं सुवीर्यै यज्ञस्य गुह्यन्नवनावमायम्। दश पञ्च त्रिपुंशतं यत्पदं तन्मे मनः शिवसङ्कल्पमस्तु। यज्जाग्रतो दूरमुदैतु सर्वं तत्सुप्तस्य तथैवेति। दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येनेनो विश्वं जगतो बभूव ये देवापि महतो जातवेदाः। तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु। ये नद्यो पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च। येनेदं जगत्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः। ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु। अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत्। सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु। एका च दश च शतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार्बुदं च न्यर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु। ये पञ्च पञ्चादश शतकं सहस्रमयुतं न्यर्बुदं च ते अग्निचित्तेष्टकास्तागुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु। वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात्। यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु। यस्येदं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुत इन्दुम्। स्थावरं जङ्गमन्द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु। परात् परतरं ब्रह्म तत्परात् परतो हरिः। यत्परात् परतो दीशं तन्मे मनः शिवसङ्कल्पमस्तु। परात् परतरं चैव तत्पराच्चैव यत्परम्। यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु। या वेदादिषु गायत्री सर्वव्यापी महेश्वरी। ऋग्यजुस्सामाथर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु। यो वै देवं महादेवं प्रयतः प्रणवः शुचिः। यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु। प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम्। ओङ्कारं प्रणवात्मानं तन्मे मनः। शिवसङ्कल्पमस्तु।